अथ तृतीयः सर्गः। श्रुत्वा वस्तु समग्रम् तद्धर्मार्थसहितम् हितम् व्यक्तमन्वेषते भूयो यद्वृत्तम् तस्य धीमतः। उपस्पृश्योदकम् सम्यङ् मुनिस्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेणान्वेषते गतिम्। रामलक्ष्मणसीताभिराज्ञा दशरथेन च सभार्येण स राष्ट्रेण यत्प्राप्तम् तत्र तत्त्वतः। हसितम् भाषितम् चैव गतिर्यावच्च चेष्टितम् तत्सर्वम् धर्मवीर्येण यथावत् सम्प्रपश्यति। स्त्रीतृतीयेन च तथा यत्प्राप्तम् चरता वने सत्यसन्धेन रामेण तत्सर्वम् चान्ववैक्षत। ततः पश्यति धर्मात्मा तत्सर्वम् योगमास्थितः। पुरा यत्तत्र निर्वृत्तम् पाणावामलकम् यथा तत्सर्वम् तत्त्वतो दृष्ट्वा धर्मेण स महामतिः। अभिरामस्य रामस्य तत्सर्वम् कर्तुमुद्यतः। कामार्थगुणसंयुक्तम् धर्मार्थगुणविस्तरम् समुद्रमिव रत्नाढ्यम् सर्वश्रुतिमनोहरम्। स यथा कथितम् पूर्वम् नारदेन महात्मना रघुवंशस्य चरितम् चकार भगवान् मुनिः। जन्म रामस्य सुमहद्वीर्यम् सर्वानुकूलताम् लोकस्य प्रियताम् क्षान्तिम् सौम्यताम् सत्यशीलताम्। नानाचित्राः कथाश्चान्या विश्वामित्रसहायने जानक्याश्च विवाहम् च धनुषश्च विभेदनम्। राम राम विवादम् च गुणान् दाशरथेस्तथा तथाभिषेकम् रामस्य कैकेय्या दुष्टभावताम्। विघातम् चाभिषेकस्य रामस्य च विवासनम् राज्ञः शोकम् विलापम् च परलोकस्य चाश्रयम्। प्रकृतीनाम् विषादम् च प्रकृतीनाम् विसर्जनम् निषादाधिपसंवादम् सूतोपावर्तनम् तथा गङ्गायाश्चापि सन्तारम् भरद्वाजस्य दर्शनम्। भरद्वाजाभ्यनुज्ञानाच्चित्रकूटस्य दर्शनम् वास्तुकर्मनिवेशम् च भरतागमनम् तथा प्रसादनम् च रामस्य पितुश्च सलिलक्रियाम्। पादुकाग्र्याभिषेकम् च नन्दिग्रामनिवासनम् दण्डकारण्यगमनम् विराधस्य वधम् तथा दर्शनम् शरभङ्गस्य सुतीक्ष्णेन समागमम्। अनसूयासमाख्याम् च अङ्गरागस्य चार्पणम् दर्शनम् चाप्यगस्त्यस्य धनुषो ग्रहणम् तथा शूर्पणख्याश्च संवादम् विरूपकरणम् तथा वधम् खरत्रिशिरसोरुत्थानम् रावणस्य च मारीचस्य वधम् चैव वैदेह्याहरणम् तथा राघवस्य विलापम् च गृध्रराजनिबर्हणम् कबन्धदर्शनम् चैव पम्पायाश्चापि दर्शनम् शबरीदर्शनम् चैव फलमूलाशनम् तथा प्रलापम् चैव पम्पायाम् हनूमद्दर्शनम् तथा ऋष्यमोकस्य गमनम् सुग्रीवेण समागमम् प्रत्ययोत्पादनम् सख्यम् वालुसुग्रीवविग्रहम् वालिप्रमथनम् चैव सुग्रीवप्रतिपादनम् ताराविलापम् समयम् वर्षरात्रनिवासनम् कोपम् राघवसिंहस्य बलानामुपसङ्ग्रहम् दिशः प्रस्थापनम् चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानम् च वृक्षस्य बिलदर्शनम् प्रायोपवेशनम् चैव सम्पातेश्चापि दर्शनम् पर्वतारोहणम् चैव सागरस्यापि लङ्घनम् समुद्रवचनाच्चैव मैनाकस्य च दर्शनम् राक्षसीतर्जनम् चैव छायाग्राहस्य दर्शनम् सिंहिकायाश्च निधनम् लङ्कामलयदर्शनम् रात्रौ लङ्काप्रवेशम् च एकस्यापि विचिन्तनम् आपानभूमिगमनमवरोधस्य दर्शनम् दर्शनम् रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानम् सीतायाश्चापि दर्शनम्
अभिज्ञानप्रदानम् च सीतायाश्चापि भाषणम् राक्षसीतर्जनम् चैव त्रिजटा स्वप्नदर्शनम् मणिप्रदानम् सीताया वृक्षभङ्गम् तथैव च राक्षसी विद्रवम् चैव किङ्कराणान्निबर्हणम् ग्रहणम् वायुसूनोश्च लङ्कादाहाभिगर्जनम् प्रतिप्लवनमेवाथ मधूनाम् हरणम् तथा राघवाश्वासनम् चैव मणिनिर्यातनम् तथा सङ्गमम् च समुद्रेण नलसेतोश्च बन्धनम् प्रतारम् च समुद्रस्य रात्रौ लङ्कावरोधनम् विभीषणेन संसर्गम् वधोपायनिवेदनम् कुम्भकर्णस्य निधनम् मेघनादनिबर्हणम् रावणस्य विनाशम् च सीतावाप्तिमरेः पुरे विभीषणाभिषेकम् च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनम् भरद्वाजसमागमम् प्रेषणम् वायुपुत्रस्य भरतेन समागमम् रामाभिषेकाभ्युदयम् सर्वसैन्यविसर्जनम् स्वराष्ट्ररञ्जनम् चैव वैदेह्याश्च विसर्जनम् अनागतम् च यत्किञ्चिद्रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 3य सर्गः।